இன்று பானு சப்தமி. சூரிய பகவான் அக்ஷய பாத்திரம் போல எந்த வரம் கேட்டாலும் உடனடியாக அருளக்கூடிய அதி அற்புதமான நாள். குறிப்பாக இன்றைய பதிவில் பார்க்க போகும் சூரிய பகவான் ஸ்தோத்திரம் சாக்ஷாத் ஸ்ரீகிருஷ்ண பெருமானே அர்ஜுனனுக்கு அருளிய ஸ்தோத்திரம். இந்த ஸ்தோத்திரத்தை ஒரு முறை இன்று பானு சப்தமியில் கேட்டால் 100 வருடங்கள் பித்ருக்களுக்கு தர்ப்பணம் கொடுத்த பலன் கிடைக்கும் என்பது பலஸ்ருதி. ஓம் நமோஸ்து சூர்யாய சஹஸ்ரரஷ்மயே सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्यायुधधारिणे नमः। यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं देवगणैः सुपूजितं विप्रैस्तुतं भावनमुक्तिगोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं ज्ञानगधन्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमयदिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं गूढमधिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं व्याधिविनाशदक्षं यदृक्यजुस्सामसु सम्प्रगीतं प्रकाशितं येन च भूर्भुवस्वः पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यत्योगिनो योगजुषां च सङ्घाः पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं सर्वजनैश्च पूजितं ज्योतिष्य कुर्यादिहमर्त्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं विष्णुचतुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं विश्वसृजं प्रसिद्धम् उत्पत्तिरक्षप्रलयप्रकल्पं यस्मिन् जगत्संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं सर्वगतस्य विष्णोः आत्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरैः योगपदानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं वेदविदोपगीतं यत्योगिनां योगपदानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। इति श्रीभविष्योद्धरणपुराणे श्रीकृष्णार्जुनसंवादे சூரியமண்டல சம்பூர்ணம். ஒருவருக்கு வாழ்க்கையில் பெரிய முன்னேற்றம் வர வேண்டும் என்றாலோ, ஐஸ்வர்யம் சேர வேண்டும் என்றாலோ, புகழ் சேர வேண்டும் என்றாலோ நமது முன்னோர்களின் ஆசீர்வாதம் மிகவும் முக்கியம். அப்படியாக இன்று பானு சப்தமியில் இந்த சூரிய கிரக ஸ்தோத்திரத்தை ஒருமுறை கேட்டால் 100 வருடங்கள் பித்ருக்களுக்கு தர்ப்பணம் கொடுத்த பலன் கிடைக்கும். இதனால் பித்ருக்களின் ஆசி நிறைவாக கிடைக்கும். அப்படிப்பட்ட அற்புதமான இந்த ஸ்தோத்திரத்தை உங்களுக்கு தெரிஞ்ச எல்லாருக்குமே கட்டாயம் பகிருங்க. இந்த வீடியோவை லைக் பண்ணுங்க. நாளைக்கு மற்றொரு பதிவில் சந்திப்போம். ஹரிஹி ஓம். மகா பெரியவா போற்றி.